अथ त्रयोविंशोऽध्यायः। श्रीशुक उवाच इत्युक्तवन्तं पुरुषं पुरातनं महानुभावोऽखिलसाधुसम्मतः बद्धाञ्जलिर्बाष्पकलाकुलेक्षणो भक्त्युद्गलो गद्गदया गिरा ब्रवीत्। बलिरुवाच अहो प्रणामाय कृतः समुद्यमः प्रपन्नभक्तार्थविधौ समाहितः यल्लोकपालैस्त्वदनुग्रहो मरैरलब्धपूर्वोपसदे सुरेर्पितः। श्रीशुक उवाच इत्युक्त्वा हरिमानम्य ब्रह्माणं सभवं ततः विवेश सुतलं प्रीतो बलिर्मुक्तः सहासुरैः। एवमिन्द्राय भगवान् प्रत्यानीय त्रिविष्टपं पूरयित्वादितेः कामम् अशासत्सकलं जगत्। लब्धप्रसादं निर्मुक्तं पौत्रं वंशधरं बलिं निशाम्य भक्तिप्रवणः प्रहराद इदमब्रवीत्। प्रहराद उवाच नेमं विरिञ्चो लभते प्रसादं न श्रीर्न शर्वः किमुतापरे ते यन्नो सुराणामसि दुर्गपालो विश्वाभिवन्द्यैरपि वन्दिताङ्घ्रिः। यत्पादपद्ममकरन्दनिषेवणेन ब्रह्मादयः शरणदाश्नुवते विभूतिः। कस्माद्वयं कुसृतयः खलयो न यस्ते दाक्षिण्यदृष्टिपदवीं भवतः प्रणीताः। चित्रं तवेहितमहो मितयोगमाया लीला विसृष्टभुवनस्य विशारदस्य सर्वात्मनः समदृशो विषमस्वभावो भक्तप्रियो यदसि कल्पतरुस्वभावः। श्रीभगवानुवाच वत्स प्रहराद भद्रं ते प्रयाहि सुतलालयं मोदमानः स्वपौत्रेण ज्ञातीनां सुखमावह। नित्यं द्रष्टासि मां तत्र गदापाणिमवस्थितं मद्दर्शनमहाह्लादध्वस्तकर्मनिबन्धनः। श्रीशुक उवाच आज्ञां भगवतो राजन् प्रहरादो बलिना सह बाढमित्यमलप्रज्ञो मूर्ध्न्याधाय कृताञ्जलिः। परिक्रम्यादिपुरुषं सर्वासुरचमूपतिः प्रणतस्तदनुज्ञातः प्रविवेश महाबिलम्। अथाहोषण सम्राजन् हरिर्नारायणोऽन्तिके आसीन मृत्विजां मध्ये सदसि ब्रह्मवादिनां ब्रह्मन् सन्तनुशिष्यस्य कर्मच्छिद्रं वितन्वतः यत्तत्कर्मसु वैषम्यं ब्रह्मदृष्टं समं भवेत्। शुक्र उवाच कुतस्तत्कर्म वैषम्यं यस्य कर्मेश्वरो भवान् यज्ञेशो यज्ञपुरुषः सर्वभावेन पूजितः मन्त्रतस्तन्त्रतश्छिद्रं देशकालार्हवस्तुतः सर्वं करोति निश्छिद्रं नाम संकीर्तनं तव। तथापि वदतो भूमन् करिष्याम्यनुशासनम् एतच्छ्रेयः परं पुंसां यत्तवाज्ञानुपालनम्। श्रीशुक उवाच अभिनन्द्य हरेराज्ञामुशना भगवानिति यज्ञच्छिद्रं समाधत्त बलिर्विप्रर्षिभिः सह। एवं बलिर्महिं राजन् भिक्षित्वा वामनो हरिः ददौ भ्रात्रे महेन्द्राय त्रिदिवं यत्परैर्हृतं प्रजापतिपतिर्ब्रह्मा देवर्षि पितृभूमिपैः दक्ष भृग्वङ्गिरो मुख्यैः कुमारेण भवेन च कश्यपस्यादितेः प्रीत्यै सर्वभूतभवाय च लोकानां लोकपालानामकरोद्वामनं पतिं वेदानां सर्वदेवानां धर्मस्य यशसः श्रियः मङ्गलानां व्रतानां च कल्पं स्वर्गापवर्गयोः उपेन्द्रं कल्पयाञ्चक्रे पतिं सर्वविभूतये तदा सर्वाणि भूतानि भृशं मुमुदिरे नृप। ततस्त्विन्द्रः पुरस्कृत्य देवयानेन वामनं लोकपालैर्दिवं निन्ये ब्रह्मणा चानुमोदितः प्राप्य त्रिभुवनं चेन्द्र उपेन्द्र भुजपालितः श्रिया परमया जुष्टो मुमुदे गतसाध्वसः ब्रह्मा शर्वः कुमारश्च भृग्वाद्या मुनयो नृप। पितरः सर्वभूतानि सिद्धा वैमानिकाश्च ये सुमहत्कर्म तद्विष्णोर्गायन्तः परमाद्भुतं धिष्ण्यानि स्वानि ते जग्मुरदितिं च शशंसिरे सर्वमेतन्मयाख्यातं भवतः कुलनन्दन उरुक्रमस्य चरितं श्रोतॄणामघमोचनं पारं महिं न उरुविक्रमतो गृणानो यः पार्थिवानि विममे सर्जांसि मर्त्यः किं जायमान उत जात उपैति मर्त्य इत्याह मन्त्रदृगृषिः पुरुषस्य यस्य य इदं देवदेवस्य हरेरद्भुतकर्मणः अवतारानुचरितं शृण्वन् याति परां गतिं क्रियमाणे कर्मणीदं दैवे पित्र्येथ मानुषे
यत्र यत्रानुकीर्त्येत तत्तेषां सुकृतं विदुः। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् अष्टमस्कन्धे वामनावतारचरिते 23 अध्यायः।